गणाधिपो भानुशशी धरासुतो बुधो गुरुर्भार्गवसूर्य नन्दनाः राहुश्च केतुश्च परं नवग्रहाः कुर्वन्तु वः पूर्णमनोरथं सदा कुर्वन्तु वः पूर्णमनोरथं सदा उपेन्द्र इन्द्रो वरुणो हुताशनः त्रिविक्रमो भानुसखशु चतुर्भुजः गन्धर्वयक्षोरग सिद्धचारणाः कुर्वन्तु वः पूर्णमनोरथं सदा कुर्वन्तु वः पूर्णमनोरथं सदा नलो दधीचिः सगरः पुरूरवा शाकुन्तलेयो भरतो धनञ्जयः रामत्रयं वैन्यबलि युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा कुर्वन्तु वः पूर्णमनोरथं सदा मनुर्मरीचिर्भृगुदक्षनारदाः पाराशरो व्यासवसिष्ठ भार्गवाः वाल्मीकि कुम्भोद्भव गर्ग गौतमाः कुर्वन्तु वः पूर्णमनोरथं सदा कुर्वन्तु वः पूर्णमनोरथं सदा रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितिश्च रुक्मिणी कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा कुर्वन्तु वः पूर्णमनोरथं सदा गंगा च क्षिप्रा यमुना सरस्वती गोदावरी नेत्रवती च नर्मदा सा चन्द्रभागा वरुणा त्वसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा कुर्वन्तु वः पूर्णमनोरथं सदा तुङ्गप्रभासो गुरुचक्रपुष्करम् गया विमुक्ता बदरीवटेश्वरः केदार पंपा सरसश्च नैमिषम् कुर्वन्तु वः पूर्णमनोरथं सदा कुर्वन्तु वः पूर्णमनोरथं सदा शङ्खश्च दूर्वासितपत्रचामरम् मणिप्रदीपो वररत्नकाञ्चनम् सम्पूर्ण कुम्भ
कुर्तो हुताशनः कुर्वन्तु वः पूर्णमनोरथं सदा कुर्वन्तु वः पूर्णमनोरथं सदा प्रयाणकाले यदि वा सुमङ्गले प्रभातकाले चन्द्रपाभिषेचने धर्मार्थकामाय जयाय भाषित व्यासेन कुर्यात्तु मनोरथं हि तत्।